विष्णुं महेश्वरम् अनेकरूपदैत्यानां नमामि पुरुषोत्तमम्। अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकी नन्दनश्रेष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः। शङ्खबृन्नन्दकी चक्रीति कीलकम् शाङ्गदन्वा गदाधर इत्यस्त्रम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगत्सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः।